श्रीचण्डिकाहृदयस्तोत्रम् विनियोगः। ॐ अस्य श्री चण्डिकाहृदयस्तोत्रमहामन्त्रस्य मार्कण्डेय ऋषिः, अनुष्टुप् छन्दः, श्रीचण्डिका देवता, ह्रां बीजं, ह्रीं शक्तिः, ह्रों कीलकम्। अस्य श्रीचण्डिकाप्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। श्रीचण्डिकायै नमः। ध्यानं समर्पयामि। ब्रह्मोवाच। अथातः सम्प्रवक्ष्यामि विस्तरेण यथा तथं चण्डिकाहृदयं गुह्यं शृणुष्वैकाग्रमानसः। ॐ ऐं ह्रीं क्लीं ह्रां ह्रीं ह्रों जय जय चामुण्डे चण्डिके त्रिदश मणिमकुटकोटीरसङ्घट्टित चरणारविन्दे गायत्री सावित्री सरस्वती महाहिक्रताभरणे भैरवरूपधारिणी प्रकटितदंष्ट्रोग्रवदने घोरे घोरानने ज्वल ज्वल ज्वाला सहस्रपरिवृते महाट्टहासबधरीकृत दिगन्तरे सर्वायुध परिपूर्णे कपालहस्ते गजाजिनोत्तरीये भूतवेतालवृन्दपरिवृते प्रकम्पितधराधरे मधुकैटमहिषासुर धूम्रलोचन चण्डमुण्डरक्तबीज शुम्भनिशुम्भादि दैत्यनिष्कण्ढके कालरात्रे महामाये शिवे नित्ये इन्द्राग्नियमनिरते वरुणवायो सोमेशान प्रधानशक्तिभूते ब्रह्मा विष्णु शिवस्तुते त्रिभुवनाधाराधारे वामे ज्येष्ठे रौद्र्यम्बिके ब्राह्मी माहेश्वरी कौमारी वैष्णवी शङ्खिनी वाराहीन्द्राणी चामुण्डा शिवदूते महाकाली महालक्ष्मी महासरस्वती स्थिते नादमध्यस्थिते महोग्रविशोरगफणामणिघटित मकुटकटकादिरत्न महाज्वालामय पादबाहुदण्डोत्तमाङ्गे महामहिषोपरे गन्धर्वविद्याधराराधिते नवरत्ननिधिकोशे तत्त्वस्वरूपे वाक्पाणिपादपायुपस्थात्मिके शब्दस्पर्शरूपरसगन्धादि स्वरूपे त्वक्चक्षुः श्रोत्रजिह्वाग्रहाण महाबुद्धिस्थिते ॐ ऐंकार ह्रींकार क्लींकार हस्ते आं क्रों आग्नेयनयनपात्रे प्रवेशय द्रां शोषय शोषय द्रीं सुकुमारय सुकुमारय श्रीं सर्वं प्रवेशय प्रवेशय त्रैलोक्यवरवर्णिनि समस्तचित्तं वशीकरु वशीकरु मम शत्रून् शीघ्रं मारय मारय। जाग्रत्स्वप्नसुषुप्त्यवस्थासु अस्मान् राजचोराग्निजलवातविषभूत शत्रुमृत्युज्वरादि स्फोटकादि नानारोगेभ्यो नानाभिचोरेभ्यो नानापवादेभ्यः परकर्म मन्त्रतन्त्रयन्त्रौषध शल्यशून्यक्षुद्रेभ्यः सम्यङ् मां रक्ष रक्ष। ॐ ऐं ह्रां ह्रीं ह्रौं ह्रैं ह्र स्फ्रां स्फ्रीं स्फ्रैं स्फ्रां स्फ्रः मम सर्वकार्याणि साधय साधय। हुं फट् स्वाहा। राजद्वारे शमशाने वा विवादे शत्रुसङ्कटे भूताग्निचोरमध्यस्थे मयि कार्याणि साधय। चण्डिकाहृदयं गुह्यं त्रिसन्ध्यं यः पठेन्नरः सर्वकामप्रदं पुंसां भुक्तिमुक्तिं प्रयच्छति। ब्रह्मोवाच। अथातः सम्प्रवक्ष्यामि विस्तरेण यथा तथं चण्डिकाहृदयं गुह्यं शृणुष्वैकाग्रमानसः। ॐ ऐं ह्रीं क्लीं ह्रां ह्रीं ह्रों जय जय चामुण्डे चण्डिके। त्रिदश मणिमकुटकोटिरसङ्घट्टित चरणारविन्दे गायत्री सावित्री सरस्वती महाहिक्रताभरणे भैरवरूपधारिणी प्रकटितदंष्ट्रोग्रवदने घोरे घोरानने ज्वल ज्वल ज्वाला सहस्रपरिवृते महाट्टहासबधरीकृतदिगन्तरे सर्वायुधपरिपूर्णे कपालहस्ते गजाजिनोत्तरीये भूतवेतालवृन्दपरिवृते प्रकम्पितधराधरे मधुकैटमहिषासुर धूम्रलोचन चण्डमुण्डरक्तबीज शुम्भनिशुम्भादि दैत्यनिष्कण्ढके कालरात्रे महामाये शिवे नित्ये इन्द्राग्नियमनिरते वरुणवायो सोमेशानप्रधानशक्तिभूते ब्रह्मा विष्णुशिवस्तुते त्रिभुवनाधाराधारे वामे ज्येष्ठे रौद्र्यम्बिके ब्राह्मी माहेश्वरी कौमारी वैष्णवी शङ्खिनी वाराहीन्द्राणी चामुण्डा शिवदूते महाकाली महालक्ष्मी महासरस्वती स्थिते नादमध्यस्थिते महोग्रविशोरगफणामणिघटित मकुटकटकादिरत्न महाज्वालामय पादबाहुदण्डोत्तमाङ्गे महामहिषोपरे गन्धर्वविद्याधराराधिते नवरत्ननिधिकोशे तत्त्वस्वरूपे वाक्पाणिपादपायुपस्थात्मिके शब्दस्पर्शरूपरसगन्धादि स्वरूपे त्वक्चक्षुः श्रोत्रजिह्वाग्रहाण महाबुद्धिस्थिते ॐ ऐंकार ह्रींकार क्लींकार हस्ते आं क्रों आग्नेयनयनपात्रे प्रवेशय द्रां शोषय शोषय द्रीं सुकुमारय सुकुमारय श्रीं सर्वं प्रवेशय प्रवेशय त्रैलोक्यवरवर्णिनि समस्तचित्तं वशीकरु वशीकरु मम शत्रून् शीघ्रं मारय मारय जाग्रत्स्वप्नसुषुप्त्यवस्थासु अस्मान् राजचोराग्निजलवातविषभूत शत्रुमृत्युज्वरादि स्फोटकादि नानारोगेभ्यो नानाभिचोरेभ्यो नानापवादेभ्यः परकर्म मन्त्रतन्त्रयन्त्रौषध शल्यशून्यक्षुद्रेभ्यः सम्यङ् मां रक्ष रक्ष। ॐ ऐं ह्रां ह्रीं ह्रौं ह्रैं ह्र स्फ्रां स्फ्रीं स्फ्रैं स्फ्रां स्फ्रः मम सर्वकार्याणि साधय साधय। हुं फट् स्वाहा। राजद्वारे शमशाने वा विवादे शत्रुसङ्कटे भूताग्निचोरमध्यस्थे मयि कार्याणि साधय। चण्डिका हृदयं गुह्यं त्रिसन्ध्यं यः पठेन्नरः सर्वकामप्रदं पुंसां भुक्तिमुक्तिं प्रयच्छति। ब्रह्मोवाच अथातः सम्प्रवक्ष्यामि विस्तरेण यथा तथं चण्डिका हृदयं गुह्यं शृणुष्वैकाग्रमानसः। ॐ ऐं ह्रीं क्लीं ह्रां ह्रीं ह्रौं जय जय चामुण्डे चण्डिके त्रिदश मणिमकुटकोटिरसङ्घट्टित चरणारविन्दे गायत्री सावित्री सरस्वती महाहिक्रताभरणे भैरवरूपधारिणी प्रकटितदंष्ट्रोग्रवदने घोरे घोरानने ज्वल ज्वल ज्वाला सहस्रपरिवृते महाट्टहासबधरीकृतदिगन्तरे सर्वायुधपरिपूर्णे कपालहस्ते गजाजिनोत्तरीये भूतवेतालवृन्दपरिवृते प्रकम्पितधराधरे मधुकैटमहिषासुर धूम्रलोचन चण्डमुण्डरक्तबीज शुम्भनिशुम्भादि दैत्यनिष्कण्ढके कालरात्रे महामाये शिवे नित्ये इन्द्राग्नियमनिरते वरुणवायो सोमेशानप्रधानशक्तिभूते ब्रह्मा विष्णुशिवस्तुते त्रिभुवनाधाराधारे वामे ज्येष्ठे रौद्र्यम्बिके। ब्राह्मी माहेश्वरी कौमारी वैष्णवी शङ्खिनी वाराहीन्द्राणी चामुण्डा शिवदूते महाकाली महालक्ष्मी महासरस्वती स्थिते नादमध्यस्थिते महोग्रविशोरगफणा मणिघटित मकुटकटकादिरत्न महाज्वालामय पादबाहुदण्डोत्तमाङ्गे महामहिषोपरे गन्धर्वविद्याधराराधिते नवरत्ननिधिकोशे तत्त्वस्वरूपे वाक्पाणिपादपायुपस्थात्मिके शब्दस्पर्शरूपरसगन्धादि स्वरूपे त्वक्चक्षुः श्रोत्रजिह्वाग्रहाण महाबुद्धिस्थिते ॐ ऐंकार ह्रींकार क्लींकार हस्ते आं क्रों आग्नेयनयनपात्रे प्रवेशय द्रां शोषय शोषय द्रीं सुकुमारय सुकुमारय श्रीं सर्वं प्रवेशय प्रवेशय त्रैलोक्यवरवर्णिनि समस्तचित्तं वशीकरु वशीकरु मम शत्रून् शीघ्रं मारय मारय। जाग्रत्स्वप्नसुषुप्त्यवस्थासु अस्मान् राजचोराग्निजलवातविषभूत शत्रुमृत्युज्वरादि स्फोटकादि नानारोगेभ्यो नानाभिचोरेभ्यो नानापवादेभ्यः परकर्म मन्त्रतन्त्रयन्त्रौषध शल्यशून्यक्षुद्रेभ्यः सम्यङ् मां रक्ष रक्ष। ॐ ऐं ह्रां ह्रीं ह्रौं ह्रैं ह्र स्फ्रां स्फ्रीं स्फ्रैं स्फ्रां स्फ्रः मम सर्वकार्याणि साधय साधय। हुं फट् स्वाहा। राजद्वारे शमशाने वा विवादे शत्रुसङ्कटे भूताग्निचोरमध्यस्थे मयि कार्याणि साधय। चण्डिका हृदयं गुह्यं त्रिसन्ध्यं यः पठेन्नरः सर्वकामप्रदं पुंसां भुक्तिमुक्तिं प्रियच्छति। ब्रह्मोवाच अथातः सम्प्रवक्ष्यामि विस्तरेण यथा तथं चण्डिका हृदयं गुह्यं शृणुष्वैकाग्रमानसः। ॐ ऐं ह्रीं क्लीं ह्रां ह्रीं ह्रौं जय जय चामुण्डे चण्डिके त्रिदश मणिमकुटकोटीरसङ्घट्टित चरणारविन्दे गायत्री सावित्री सरस्वती महाहिक्रताभरणे भैरवरूपधारिणी प्रकटितदंष्ट्रोग्रवदने घोरे घोरानने ज्वल ज्वल ज्वाला सहस्रपरिवृते महाट्टहासबधरीकृतदिगन्तरे सर्वायुधपरिपूर्णे कपालहस्ते गजाजिनोत्तरीये भूतवेतालवृन्दपरिवृते प्रकम्पितधराधरे मधुकैटमहिषासुर धूम्रलोचन चण्डमुण्डरक्तबीज शुम्भनिशुम्भादि दैत्यनिष्कण्ढके कालरात्रे महामाये शिवे नित्ये इन्द्राग्नियमनिरते वरुणवायो सोमेशानप्रधानशक्तिभूते ब्रह्मा विष्णुशिवस्तुते त्रिभुवनाधाराधारे वामे ज्येष्ठे रौद्र्यम्बिके ब्राह्मी माहेश्वरी कौमारी वैष्णवी शङ्खिनी वाराहीन्द्राणी चामुण्डा शिवदूते महाकाली महालक्ष्मी महासरस्वती स्थिते नादमध्यस्थिते महोग्रविशोरगफणा मणिघटित मकुटकटकादिरत्न महाज्वालामय पादबाहुदण्डोत्तमाङ्गे महामहिषोपरे गन्धर्वविद्याधराराधिते नवरत्ननिधिकोशे तत्त्वस्वरूपे वाक्पाणिपादपायुपस्थात्मिके शब्दस्पर्शरूपरसगन्धादि स्वरूपे त्वक्चक्षुः श्रोत्रजिह्वाग्रहाण महाबुद्धिस्थिते ॐ ऐंकार ह्रींकार क्लींकार हस्ते आं क्रों आग्नेयनयनपात्रे प्रवेशय द्रां शोषय शोषय द्रीं सुकुमारय सुकुमारय श्रीं सर्वं प्रवेशय प्रवेशय त्रैलोक्यवरवर्णिनि। समस्तचित्तं वशीकरु वशीकरु मम शत्रून् शीघ्रं मारय मारय। जाग्रत्स्वप्नसुषुप्त्यवस्थासु अस्मान् राजचौराग्निजलवातविषभूत शत्रुमृत्युज्वरादि स्फोटकादि नानारोगेभ्यो नानाभिचोरेभ्यो नानापवादेभ्यः परकर्म मन्त्रतन्त्रयन्त्रौषध शल्यशून्यक्षुद्रेभ्यः सम्यङ् मां रक्ष रक्ष। ॐ ऐं ह्रां ह्रीं ह्रौं ह्रैं ह्र स्फ्रां स्फ्रीं स्फ्रैं स्फ्रां स्फ्रः मम सर्वकार्याणि साधय साधय। हुं फट् स्वाहा। राजद्वारे शमशाने वा विवादे शत्रुसङ्कटे भूताग्निचोरमध्यस्थे मयि कार्याणि साधय। चण्डिका हृदयं गुह्यं त्रिसन्ध्यं यः पठेन्नरः सर्वकामप्रदं पुंसां भुक्तिमुक्तिं प्रियच्छते। ब्रह्मोवाच अथातः सम्प्रवक्ष्यामि विस्तरेण यथा तथं चण्डिका हृदयं गुह्यं शृणुष्वैकाग्रमानसः। ॐ ऐं ह्रीं क्लीं ह्रां ह्रीं ह्रौं जय जय चामुण्डे चण्डिके त्रिदश मणिमकुटकोटीरसङ्घट्टित चरणारविन्दे गायत्री सावित्री सरस्वती महाहिक्रताभरणे भैरवरूपधारिणी प्रकटितदंष्ट्रोग्रवदने घोरे घोरानने ज्वल ज्वल ज्वाला सहस्रपरिवृते महाट्टहासबधरीकृतदिगन्तरे सर्वायुधपरिपूर्णे कपालहस्ते गजाजिनोत्तरीये भूतवेतालवृन्दपरिवृते प्रकम्पितधराधरे मधुकैटमहिषासुर धूम्रलोचन चण्डमुण्डरक्तबीज शुम्भनिशुम्भादि दैत्यनिष्कण्ढके कालरात्रे महामाये शिवे नित्ये इन्द्राग्नियमनिरते वरुणवायो सोमेशानप्रधानशक्तिभूते ब्रह्मा विष्णुशिवस्तुते त्रिभुवनाधाराधारे वामे ज्येष्ठे रौद्र्यम्बिके ब्राह्मी माहेश्वरी कौमारी वैष्णवी शङ्खिनी वाराहीन्द्राणी चामुण्डा शिवदूते महाकाली महालक्ष्मी महासरस्वती स्थिते नादमध्यस्थिते महोग्रविशोरगफणामणिघटित मकुटकटकादिरत्न महाज्वालामय पादबाहुदण्डोत्तमाङ्गे महामहिषोपरे गन्धर्वविद्याधराराधिते नवरत्ननिधिकोशे तत्त्वस्वरूपे वाक्पाणिपादपायुपस्थात्मिके शब्दस्पर्शरूपरसगन्धादि स्वरूपे त्वक्चक्षुः श्रोत्रजिह्वाग्रहाण महाबुद्धिस्थिते ॐ ऐंकार ह्रींकार क्लींकार हस्ते आं क्रों आग्नेयनयनपात्रे प्रवेशय द्रां शोषय शोषय द्रीं सुकुमारय सुकुमारय श्रीं सर्वं प्रवेशय प्रवेशय त्रैलोक्यवरवर्णिनि समस्तचित्तं वशीकरु वशीकरु मम शत्रून् शीघ्रं मारय मारय। जाग्रत्स्वप्नसुषुप्त्यवस्थासु अस्मान् राजचौराग्निजलवातविषभूत शत्रुमृत्युज्वरादि स्फोटकादि नानारोगेभ्यो नानाभिचोरेभ्यो नानापवादेभ्यः परकर्म मन्त्रतन्त्रयन्त्रौषध शल्यशून्यक्षुद्रेभ्यः सम्यङ् मां रक्ष रक्ष। ॐ ऐं ह्रां ह्रीं ह्रौं ह्रैं ह्र स्फ्रां स्फ्रीं स्फ्रैं स्फ्रां स्फ्रः मम सर्वकार्याणि साधय साधय। हुं फट् स्वाहा। राजद्वारे शमशाने वा विवादे शत्रुसङ्कटे भूताग्निचोरमध्यस्थे मयि कार्याणि साधय। चण्डिका हृदयं गुह्यं त्रिसन्ध्यं यः पठेन्नरः सर्वकामप्रदं पुंसां भुक्तिमुक्तिं प्रियच्छते। ब्रह्मोवाच अथा तत्सम्प्रवक्ष्यामि विस्तरेण यथा तथं। चण्डिकाहृदयं गुह्यं शृणुष्वैकाग्रमानसः। ॐ ऐं ह्रीं क्लीं ह्रां ह्रीं ह्रौं जय जय चामुण्डे चण्डिके त्रिदश मणिमकुटकोटीरसङ्घट्टित चरणारविन्दे गायत्री सावित्री सरस्वती महाहिक्रताभरणे भैरवरूपधारिणी प्रकटितदंष्ट्रोग्रवदने घोरे घोरानने ज्वल ज्वल ज्वाला सहस्रपरिवृते महाट्टहासबधरीकृतदिगन्तरे सर्वायुधपरिपूर्णे कपालहस्ते गजाजिनोत्तरीये भूतवेतालवृन्दपरिवृते प्रकम्पितधराधरे मधुकैटमहिषासुर धूम्रलोचन चण्डमुण्डरक्तबीज शुम्भनिशुम्भादि दैत्यनिष्कण्ढके कालरात्रे महामाये शिवे नित्ये इन्द्राग्नियमनिरते वरुणवायो सोमेशानप्रधानशक्तिभूते ब्रह्मा विष्णुशिवस्तुते त्रिभुवनाधाराधारे वामे ज्येष्ठे रौद्र्यम्बिके ब्राह्मी माहेश्वरी कौमारी वैष्णवी शङ्खिनी वाराहीन्द्राणी चामुण्डा शिवदूते महाकाली महालक्ष्मी महासरस्वती स्थिते नादमध्यस्थिते महोग्रविशोरगफणामणिघटित मकुटकटकादिरत्न महाज्वालामय पादबाहुदण्डोत्तमाङ्गे महामहिषोपरे गन्धर्वविद्याधराराधिते नवरत्ननिधिकोशे तत्त्वस्वरूपे वाक्पाणिपादपायुपस्थात्मिके शब्दस्पर्शरूपरसगन्धादि स्वरूपे त्वक्चक्षुः श्रोत्रजिह्वाग्रहाण महाबुद्धिस्थिते ॐ ऐंकार ह्रींकार क्लींकार हस्ते आं क्रों आग्नेयनयनपात्रे प्रवेशय द्रां शोषय शोषय द्रीं सुकुमारय सुकुमारय श्रीं सर्वं प्रवेशय प्रवेशय त्रैलोक्यवरवर्णिनि समस्तचित्तं वशीकरु वशीकरु मम शत्रून् शीघ्रं मारय मारय। जाग्रत्स्वप्नसुषुप्त्यवस्थासु अस्मान् राजचोराग्निजलवातविषभूत शत्रुमृत्युज्वरादिस्फोटकादि नानारोगेभ्यो नानाभिचोरेभ्यो नानापवादेभ्यः परकर्ममन्त्रतन्त्रयन्त्रौषध शल्यशून्यक्षुद्रेभ्यः सम्यङ् मां रक्ष रक्ष। ॐ ऐं ह्रां ह्रीं ह्रौं ह्रैं ह्र स्फ्रां स्फ्रीं स्फ्रैं स्फ्रां स्फ्रः मम सर्वकार्याणि साधय साधय। हुं फट् स्वाहा। राजद्वारे शमशाने वा विवादे शत्रुसङ्कटे भूताग्निचोरमध्यस्थे मयि कार्याणि साधय। चण्डिकाहृदयं गुह्यं त्रिसन्ध्यं यः पठेन्नरः सर्वकामप्रदं पुंसां भुक्तिमुक्तिं प्रयच्छति। ब्रह्मोवाच अथा तत्सम्प्रवक्ष्यामि विस्तरेण यथा तथं। चण्डिकाहृदयं गुह्यं शृणुष्वैकाग्रमानसः। ॐ ऐं ह्रीं क्लीं ह्रां ह्रीं ह्रौं जय जय चामुण्डे चण्डिके त्रिदश मणिमकुटकोटीरसङ्घट्टित चरणारविन्दे गायत्री सावित्री सरस्वती महाहिक्रताभरणे भैरवरूपधारिणी प्रकटितदंष्ट्रोग्रवदने घोरे घोरानने ज्वल ज्वल ज्वाला सहस्रपरिवृते महाट्टहासबधरीकृतदिगन्तरे सर्वायुधपरिपूर्णे कपालहस्ते गजाजिनोत्तरीये भूतवेतालवृन्दपरिवृते प्रकम्पितधराधरे मधुकैटमहिषासुर धूम्रलोचन चण्डमुण्डरक्तबीज शुम्भनिशुम्भादि दैत्यनिष्कण्ढके कालरात्रे महामाये शिवे नित्ये इन्द्राग्नियमनिरते वरुणवायो सोमेशान प्रधान शक्तिभूते ब्रह्मा विष्णु शिवस्तुते त्रिभुवनाधाराधारे वामे ज्येष्ठे रौद्र्यम्बिके ब्राह्मी माहेश्वरे कौमारी वैष्णवे शङ्खिनी वाराहीन्द्राणी चामुण्डा शिवदूते महाकाली महालक्ष्मी महासरस्वती स्थिते नादमध्यस्थिते महोग्रविशोरगफणामणिघटित मकुटकटकादिरत्न महाज्वालामय पादबाहुदण्डोत्तमाङ्गे महामहिषोपरे गन्धर्वविद्याधराराधिते नवरत्ननिधिकोशे तत्त्वस्वरूपे वाक्पाणिपादपायुपस्थात्मिके शब्दस्पर्शरूपरसगन्धादि स्वरूपे त्वक्चक्षुः श्रोत्रजिह्वाग्रहाण महाबुद्धिस्थिते ॐ ऐंकार ह्रींकार क्लींकार हस्ते आं क्रों आग्नेयनयनपात्रे प्रवेशय द्रां शोषय शोषय द्रीं सुकुमारय सुकुमारय श्रीं सर्वं प्रवेशय प्रवेशय त्रैलोक्यवरवर्णिनि समस्तचित्तं वशीकरु वशीकरु मम शत्रून् शीघ्रं मारय मारय। जाग्रत्स्वप्नसुषुप्त्यवस्थासु अस्मान् राजचोराग्निजलवातविषभूत शत्रुमृत्युज्वरादिस्फोटकादि नानारोगेभ्यो नानाभिचोरेभ्यो नानापवादेभ्यः परकर्म मन्त्रतन्त्रयन्त्रौषध शल्यशून्यक्षुद्रेभ्यः सम्यङ् मां रक्ष रक्ष। ॐ ऐं ह्रां ह्रीं ह्रौं ह्रैं ह्र स्फ्रां स्फ्रीं स्फ्रैं स्फ्रां स्फ्रः मम सर्वकार्याणि साधय साधय। हुं फट् स्वाहा। राजद्वारे शमशाने वा विवादे शत्रुसङ्कटे भूताग्निचोरमध्यस्थे मयि कार्याणि साधय। चण्डिका हृदयं गुह्यं त्रिसन्ध्यं यः पठेन्नरः सर्वकामप्रदं पुंसां भुक्तिमुक्तिं प्रयच्छति। ब्रह्मोवाच अथातः सम्प्रवक्ष्यामि विस्तरेण यथा तथं चण्डिका हृदयं गुह्यं शृणुष्वैकाग्रमानसः। ॐ ऐं ह्रीं क्लीं ह्रां ह्रीं ह्रौं जय जय चामुण्डे चण्डिके त्रिदश मणिमकुटकोटीरसङ्घट्टित चरणारविन्दे गायत्री सावित्री सरस्वती महाहिक्रताभरणे भैरवरूपधारिणी प्रकटितदंष्ट्रोग्रवदने घोरे घोरानने ज्वल ज्वल ज्वाला सहस्रपरिवृते महाट्टहासबधरीकृतदिगन्तरे सर्वायुधपरिपूर्णे कपालहस्ते गजाजिनोत्तरीये भूतवेतालवृन्दपरिवृते प्रकम्पितधराधरे मधुकैटमहिषासुर धूम्रलोचन चण्डमुण्डरक्तबीज शुम्भनिशुम्भादि दैत्यनिष्कण्ढके कालरात्रे महामाये शिवे नित्ये इन्द्राग्नियमनिरते वरुणवायो सोमेशान प्रधानशक्तिभूते ब्रह्मा विष्णु शिवस्तुते त्रिभुवनाधाराधारे वामे ज्येष्ठे रौद्र्यम्बिके ब्राह्मी माहेश्वरे कौमारी वैष्णवे शङ्खिनी वाराहीन्द्राणी चामुण्डा शिवदूते महाकाली महालक्ष्मी महासरस्वती स्थिते नादमध्यस्थिते महोग्रविशोरगफणामणिघटित मकुटकटकादिरत्न महाज्वालामय पादबाहुदण्डोत्तमाङ्गे महामहिषोपरे गन्धर्वविद्याधराराधिते नवरत्ननिधिकोशे तत्त्वस्वरूपे वाक्पाणिपादपायुपस्थात्मिके शब्दस्पर्शरूपरसगन्धादि स्वरूपे त्वक्चक्षुः श्रोत्रजिह्वाग्रहाण महाबुद्धिस्थिते। ॐ ऐंकार ह्रींकार क्लींकार हस्ते। आं क्रों आग्नेयनयनपात्रे प्रवेशय। द्रां शोषय शोषय। द्रीं सुकुमारय सुकुमारय। श्रीं सर्वं प्रवेशय प्रवेशय। त्रैलोक्यवरवर्णिनि समस्तचित्तं वशीकरु वशीकरु। मम शत्रून् शीघ्रं मारय मारय। जाग्रत्स्वप्नसुषुप्त्यवस्थासु अस्मान् राजचौराग्निजलवातविषभूत शत्रुमृत्युज्वरादि स्फोटकादि नानारोगेभ्यो नानाभिचोरेभ्यो नानापवादेभ्यः परकर्म मन्त्रतन्त्रयन्त्रौषध शल्यशून्यक्षुद्रेभ्यः सम्यङ् मां रक्ष रक्ष। ॐ ऐं ह्रां ह्रीं ह्रौं ह्रैं ह्र स्फ्रां स्फ्रीं स्फ्रैं स्फ्रां स्फ्रः। मम सर्वकार्याणि साधय साधय। हुं फट् स्वाहा। राजद्वारे शमशाने वा विवादे शत्रुसङ्कटे भूताग्निचोरमध्यस्थे मयि कार्याणि साधय। चण्डिका हृदयं गुह्यं त्रिसन्ध्यं यः पठेन्नरः सर्वकामप्रदं पुंसां भुक्तिमुक्तिं प्रियच्छते। ब्रह्मोवाच। अथातः सम्प्रवक्ष्यामि विस्तरेण यथा तथं। चण्डिका हृदयं गुह्यं शृणुष्वैकाग्रमानसः। ॐ ऐं ह्रीं क्लीं ह्रां ह्रीं ह्रौं जय जय चामुण्डे चण्डिके त्रिदश मणिमकुटकोटीरसङ्घट्टित चरणारविन्दे गायत्री सावित्री सरस्वती महाहिक्रताभरणे भैरवरूपधारिणी प्रकटितदंष्ट्रोग्रवदने घोरे घोरानने ज्वल ज्वल ज्वाला सहस्रपरिवृते महाट्टहासबधरीकृतदिगन्तरे सर्वायुधपरिपूर्णे कपालहस्ते गजाजिनोत्तरीये भूतवेतालवृन्दपरिवृते प्रकम्पितधराधरे मधुकैटमहिषासुर धूम्रलोचन चण्डमुण्डरक्तबीज शुम्भनिशुम्भादि दैत्यनिष्कण्ढके कालरात्रे महामाये शिवे नित्ये इन्द्राग्नियमनिरते वरुणवायो सोमेशानप्रधानशक्तिभूते ब्रह्मा विष्णुशिवस्तुते त्रिभुवनाधाराधारे वामे ज्येष्ठे रौद्र्यम्बिके ब्राह्मी माहेश्वरे कौमारी वैष्णवे शङ्खिनी वाराहीन्द्राणी चामुण्डा शिवदूते महाकाली महालक्ष्मी महासरस्वती स्थिते नादमध्यस्थिते महोग्रविशोरगफणामणिघटित मकुटकटकादिरत्नमहाज्वालामय पादबाहुदण्डोत्तमाङ्गे महामहिषोपरे गन्धर्वविद्याधराराधिते नवरत्ननिधिकोशे तत्त्वस्वरूपे वाक्पाणिपादपायुपस्थात्मिके शब्दस्पर्शरूपरसगन्धादि स्वरूपे त्वक्चक्षुः श्रोत्रजिह्वाग्रहाण महाबुद्धिस्थिते ॐ ऐंकार ह्रींकार क्लींकार हस्ते। आं क्रों आग्नेयनयनपात्रे प्रवेशय। द्रां शोषय शोषय। द्रीं सुकुमारय सुकुमारय। श्रीं सर्वं प्रवेशय प्रवेशय। त्रैलोक्यवरवर्णिनि समस्तचित्तं वशीकरु वशीकरु। मम शत्रून् शीघ्रं मारय मारय। जाग्रत्स्वप्नसुषुप्त्यवस्थासु अस्मान् राजचौराग्निजलवातविषभूत शत्रुमृत्युज्वरादि स्फोटकादि नानारोगेभ्यो नानाभिचोरेभ्यो नानापवादेभ्यः परकर्म मन्त्रतन्त्रयन्त्रौषध शल्यशून्यक्षुद्रेभ्यः सम्यङ् मां रक्ष रक्ष। ॐ ऐं ह्रां ह्रीं ह्रौं ह्रैं ह्र स्फ्रां स्फ्रीं स्फ्रैं स्फ्रां स्फ्रः। मम सर्वकार्याणि साधय साधय। हुं फट् स्वाहा। राजद्वारे शमशाने वा विवादे शत्रुसङ्कटे भूताग्निचोरमध्यस्थे मयि कार्याणि साधय। चण्डिका हृदयं गुह्यं त्रिसन्ध्यं यः पठेन्नरः सर्वकामप्रदं पुंसां भुक्तिमुक्तिं प्रियच्छते। ब्रह्मोवाच। अथातः सम्प्रवक्ष्यामि विस्तरेण यथा तथं चण्डिका हृदयं गुह्यं शृणुष्वैकाग्रमानसः। ॐ ऐं ह्रीं क्लीं ह्रां ह्रीं ह्रौं जय जय चामुण्डे चण्डिके त्रिदश मणिमकुटकोटीरसङ्घट्टित चरणारविन्दे गायत्री सावित्री सरस्वती महाहिक्रताभरणे भैरवरूपधारिणी प्रकटितदंष्ट्रोग्रवदने घोरे घोरानने ज्वल ज्वल ज्वाला सहस्रपरिवृते महाट्टहासबधरीकृतदिगन्तरे सर्वायुधपरिपूर्णे कपालहस्ते गजाजिनोत्तरीये भूतवेतालवृन्दपरिवृते प्रकम्पितधराधरे मधुकैटमहिषासुर धूम्रलोचन चण्डमुण्डरक्तबीज शुम्भनिशुम्भादि दैत्यनिष्कण्ढके कालरात्रे महामाये शिवे नित्ये इन्द्राग्नियमनिरते वरुणवायो सोमेशानप्रधानशक्तिभूते ब्रह्मा विष्णुशिवस्तुते त्रिभुवनाधाराधारे वामे ज्येष्ठे रौद्र्यम्बिके ब्राह्मी माहेश्वरी कौमारी वैष्णवी शङ्खिनी वाराहीन्द्राणी चामुण्डा शिवदूते महाकाली महालक्ष्मी महासरस्वती स्थिते नादमध्यस्थिते महोग्रविशोरगफणामणिघटित मकुटकटकादिरत्न महाज्वालामय पादबाहुदण्डोत्तमाङ्गे महामहिषोपरे गन्धर्वविद्याधराराधिते नवरत्ननिधिकोशे तत्त्वस्वरूपे वाक्पाणिपादपायुपस्थात्मिके शब्दस्पर्शरूपरसगन्धादि स्वरूपे त्वक्चक्षुः श्रोत्रजिह्वाग्रहाण महाबुद्धिस्थिते ॐ ऐंकार ह्रींकार क्लींकार हस्ते आं क्रों आग्नेयनयनपात्रे प्रवेशय द्रां शोषय शोषय द्रीं सुकुमारय सुकुमारय श्रीं सर्वं प्रवेशय प्रवेशय त्रैलोक्यवरवर्णिनि समस्तचित्तं वशीकरु वशीकरु मम शत्रून् शीघ्रं मारय मारय। जाग्रत्स्वप्नसुषुप्त्यवस्थासु अस्मान् राजचोराग्निजलवातविषभूत शत्रुमृत्युज्वरादि स्फोटकादि नानारोगेभ्यो नानाभिचोरेभ्यो नानापवादेभ्यः परकर्म मन्त्रतन्त्रयन्त्रौषध शल्यशून्यक्षुद्रेभ्यः सम्यङ् मां रक्ष रक्ष। ॐ ऐं ह्रां ह्रीं ह्रौं ह्रैं ह्र स्फ्रां स्फ्रीं स्फ्रैं स्फ्रां स्फ्रः मम सर्वकार्याणि साधय साधय। हुं फट् स्वाहा। राजद्वारे शमशाने वा विवादे शत्रुसङ्कटे भूताग्निचोरमध्यस्थे मयि कार्याणि साधय। चण्डिका हृदयं गुह्यं त्रिसन्ध्यं यः पठेन्नरः सर्वकामप्रदं पुंसां भुक्तिमुक्तिं प्रियच्छते। ब्रह्मोवाच। अथातः सम्प्रवक्ष्यामि विस्तरेण यथा तथं चण्डिका हृदयं गुह्यं शृणुष्वैकाग्रमानसः। ॐ ऐं ह्रीं क्लीं ह्रां ह्रीं ह्रौं जय जय चामुण्डे चण्डिके त्रिदश मणिमकुटकोटीरसङ्घट्टित चरणारविन्दे गायत्री सावित्री सरस्वती महाहिक्रताभरणे भैरवरूपधारिणी प्रकटितदंष्ट्रोग्रवदने घोरे घोरानने ज्वल ज्वल ज्वाला सहस्रपरिवृते महाट्टहासबधरीकृतदिगन्तरे सर्वायुधपरिपूर्णे। कपालहस्ते गजाजिनोत्तरीये भूतवेतालवृन्दपरिवृते प्रकम्पितधराधरे मधुकैटमहिषासुर धूम्रलोचन चण्डमुण्डरक्तबीज शुम्भनिशुम्भादि दैत्यनिष्कण्ढके कालरात्रे महामाये शिवे नित्ये इन्द्राग्नियमनिरते वरुणवायो सोमेशानप्रधानशक्तिभूते ब्रह्मा विष्णुशिवस्तुते त्रिभुवनाधाराधारे वामे ज्येष्ठे रौद्र्यम्बिके ब्राह्मी माहेश्वरे कौमारी वैष्णवे शङ्खिनी वाराहीन्द्राणी चामुण्डा शिवदूते महाकाली महालक्ष्मी महासरस्वती स्थिते नादमध्यस्थिते महोग्रविशोरगफणामणिघटित मकुटकटकादिरत्न महाज्वालामय पादबाहुदण्डोत्तमाङ्गे महामहिषोपरे गन्धर्वविद्याधराराधिते नवरत्ननिधिकोशे तत्त्वस्वरूपे वाक्पाणिपादपायुपस्थात्मिके शब्दस्पर्शरूपरसगन्धादि स्वरूपे त्वक्चक्षुः श्रोत्रजिह्वाग्रहाण महाबुद्धिस्थिते ॐ ऐंकार ह्रींकार क्लींकार हस्ते आं क्रों आग्नेयनयनपात्रे प्रवेशय द्रां शोषय शोषय द्रीं सुकुमारय सुकुमारय श्रीं सर्वं प्रवेशय प्रवेशय त्रैलोक्यवरवर्णिनि समस्तचित्तं वशीकरु वशीकरु मम शत्रून् शीघ्रं मारय मारय। जाग्रत्स्वप्नसुषुप्त्यवस्थासु अस्मान् राजचोराग्निजलवातविषभूत शत्रुमृत्युज्वरादिस्फोटकादि नानारोगेभ्यो नानाभिचोरेभ्यो नानापवादेभ्यः परकर्ममन्त्रतन्त्रयन्त्रौषध शल्यशून्यक्षुद्रेभ्यः सम्यङ् मां रक्ष रक्ष। ॐ ऐं ह्रां ह्रीं ह्रौं ह्रैं ह्र स्फ्रां स्फ्रीं स्फ्रैं स्फ्रां स्फ्रः मम सर्वकार्याणि साधय साधय। हुं फट् स्वाहा। राजद्वारे शमशाने वा विवादे शत्रुसङ्कटे भूताग्निचोरमध्यस्थे मयि कार्याणि साधय। चण्डिका हृदयं गुह्यं त्रिसन्ध्यं यः पठेन्नरः सर्वकामप्रदं पुंसां भुक्तिमुक्तिं प्रयच्छति। श्रीचण्डिका हृदयस्तोत्रं श्रीचण्डिकार्पणमस्तु। ॐ श्रीचण्डिकायै नमः।